श्रीराम। यथा चारोपितो वृक्षो जातश्चान्तर्निवेशने महांश्च सुदुरारोहो महास्कन्धः प्रशाखवान् यथा चारोपितो वृक्षो जातश्चान्तर्निवेशने महांश्च सुदुरारोहो महास्कन्धः प्रशाखवान् यथा चारोपितो वृक्षो जातश्चान्तर्निवेशने महांश्च सुदुरारोहो महास्कन्धः प्रशाखवान्। शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थं यस्य हेतोः सरोप्यते शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थं यस्य हेतोः सरोप्यते शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थं यस्य हेतोः सरोप्यते। एषोपमा महाबाहो त्वदर्थं वेत्तुमर्हसि यद्यस्मान्मनुजेन्द्रत्वं भक्ताद्धृत्यान्न शाधिः एषोपमा महाबाहो त्वदर्थं वेत्तुमर्हसि यद्यस्मान्मनुजेन्द्रत्वं भक्तान् भृत्यान्न शाधिः एषोपमा महाबाहो त्वदर्थं वेत्तुमर्हसि यद्यस्मान्मनुजेन्द्रत्वं भक्तान् भृत्यान्न शाधिः। जगदद्याभिषिक्तं त्वा मनुपश्यतु सर्वतः प्रतपन्तमिवादित्यं मध्याह्ने दीप्ततेजसं जगदद्याभिषिक्तं त्वा मनुपश्यतु सर्वतः प्रतपन्तमिवादित्यं मध्याह्ने दीप्ततेजसं जगदद्याभिषिक्तं त्वा मनुपश्यतु सर्वतः प्रतपन्तमिवादित्यं मध्याह्ने दीप्ततेजसम्। तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव।